ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्य पृथिवी सस्यशालिनी देशोऽयं शोभरहिता ब्राह्मणाः सन्तु निर्भया अपुत्राः पुत्रिणः सन्तु सौत्रिणः लोककल्याणमस्तु सर्वे जनाः सुखिनो भवन्तु सर्वव्याधि निवारण सिद्धिरस्तु संकल्पित कार्य सिद्धिरस्तु तेलंगाणा महातल्ली संपूर्ण अनुग्रह सिद्धिरस्तु तदास्तु विजयोस्तु ओम यो वैतां ब्रह्मणो वेद अमृतेन वृतां पुरीं तस्मै ब्रह्म च आयुं कीर्तिं प्रजां ददुः भागधेयेनैवैनं प्रणयति ब्राह्मण आरुषेय बुद्धरेतु ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यानाश्लीलं कीर्तये देता एव देवता प्रीणाति शतमानं भवति शतायुः पुरुषस्य देवेन्द्रिये आयुष्येवेन्द्रिये प्रतिष्ठति यजमानस्य अस्य इष्टकाम्यः सिद्धिरस्तु तदास्तु शीघ्रमेव राष्ट्र अभिवृद्धि प्राप्तिरस्तु तदास्तु यजमानस्य गोत्राभिवंशाभिवृद्धिरस्तु तदास्तु लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। Please do subscribe to Telugu Rajyam channel. Please do subscribe to Telugu Rajyam channel. Please do subscribe to Telugu Rajyam channel. హాయ్ అండి, నేను మీ ఆర్పీని నెల్లూరు పెద్దారెడ్డి చేపల పులుసు ఓనర్ని. మీరు తెలుగు రాజ్యం అనే ఈ యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకుని మంచి మంచి వీడియోలతో వస్తారు. థ్యాంక్ యూ సో మచ్. Hi people, I'm Sonakshi Verma and you please watch Telugu Rajyam and please subscribe to the channel.